पौष बुधवारविशेष श्रीगणेशस्तोत्र एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्मदेहं गणनायकम् मम जीकृष्णाजिनादरं जी ना नागयज्ञोपवीतिनं बालेन्दुसुकलामौलिं वन्दे अङ्गणनायकम् अम्बिकाहृदयानन्दं हृदयानन्दं मातृविपरिवेष्टितं भक्तिप्रियं मदोन्मत्तं वन्दे अङ्गणनायकं चित्ररत्नविचित्रङ्गं चित्रमाला विभूषितम् चित्ररूपधरं देवं वन्ददेवहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशंकुशधरं देवं वन्दुदेहं गणनायकं मूषकोत्तममारुह्या देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देहं गणनायकं यक्षकिं नरगन्धर्वै सदा स्तूयमानं महाबाहुं वन्मदेहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्मदेहं गणनायकं गणाष्टकर्मिरं पुण्यं य पटे सदतन्नरः सिद्ध्यन्ति सर्वकार्याणि विद्यबन्धनबान् भवेत्